हर हर नमः पार्वती पतये, हर हर महादेव। जगत पितरौ वंदे पार्वती परमेश्वरौ। नमस्ते। द हिंदू टेंपल सोसाइटी ऑफ नॉर्थ अमेरिका, श्री महावल्लभ गणपति देवस्थान, फ्लशिंग न्यूयॉर्क सिटी, वेलकम्स एवरीवन टू दिस ऑनलाइन चांटिंग ऑफ श्लोका एंड प्रेयर स्पेशली अरेंज्ड ऑन अकाउंट ऑफ श्री गणेश चतुर्थी नवदिन महोत्सव 2020. Today is August 15th and it is Indian Independence Day too. Temple wishes everyone on this auspicious day. Today being the first day of Sri Ganesha Navadina Brahmotsava, we shall do prayer and chant Sri Ganapati Atharva Shirsha Upanishad. You may view or download this Upanishad text from nyganeshtemple.org, the temple's website. Devotees either follow the priest or quietly listen to the chanting continuously for about 15 minutes. At the end, there will be Vishesha Sodasha Upachara Puja followed by Sarva Devata Harati. We will have darshan of all the devatas of the temple. Sarve Janaha Sukhino Bhavantu. Om Shri Gurubhyo Namaha. हरिः ॐ अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे ॐ श्री महावल्लभ गणपतये नमः ॐ भद्रं कर्णे विश्रुणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृदं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवारोचानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवचोध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वा जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः
त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तथा तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चार्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निषद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ भं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणम् अभयं वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवालोचानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्त्व जायते सर्वं जगदिदं त्वत्त्व तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः
त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरः गणादीं पूर्वमुच्चार्य वर्णादीः तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तथा तारेण रुद्धम् एतत्तवमनुस्वरूपम् यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्द्यरूपम् बिन्दुरुत्तररूपम् नादः सन्तानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निषद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकमलवाससम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो वराटपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरधमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः
त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सुवरा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तथा तारेण रुद्धम् एतत्तव मनस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निजर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् अभयं वरदं हस्ते बिभ्राणं भूषकध्वजम् रक्तं लम्बोदरं सूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमतपतये नमस्ते अस्तु लम्भोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः भद्रं कर्णे विश्रुणयामधेवाः भद्रं पश्येमाक्षभिर्यजत्राः सिंहैरङ्गैस्तष्टवागुंसस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः गुह्यादिगुह्यगोप्ता त्वं गृहाणास्पत्कृतं जपम् सिद्धिर्भवतु मे देवा त्वत्प्रसादात् गणेश्वरा Devotees, the Upanishad that we chanted now is said to bestow all our desires and wishes. May God bless us for a long and fruitful life. Ganesha Chaturthi Navadina Brahmotsavam commenced today morning with Dvaja Rohanam and festival continues through Sunday, August 23rd. Today's special alankaram to Moolavar is Rajatha, silver kavacha alankaram, and for Utsavar it is Sri Shiva Ganapati alankaram. In a few moments from now, we would be blessed to view the special Shodasha Upachara Puja followed by Sarva Devata Harati in the Mahamantapam. Please join us virtually tomorrow again at 6 p.m. to chant along with the priest the more vibrant, energetic Sri Ganesha Moola Mantra. Devotees, if you plan to visit the temple, please refer to the temple's website for more details on darshan times, procedures, and the strict adherence of New York State and City guidelines with regard to congregations, gatherings, participation in religious events at the temple. Devotees, you may please register online to perform Sri Swarna Gauri Puja, Mruti Ganapati Puja, and Ganapati Puja to be performed by children through Zoom meeting, virtually guided by our priest. Those who have already registered
please come to the temple and collect the puja kit. Devotees, now please stay for Upachara Puja and Sarva Devata Harti, which will happen from the Mahamantapa, and we'll have darshan of all the Devatas in the next few minutes. Those who are participating in this live chanting through YouTube or Facebook, you may have to refresh or restart if required the same page, as we would be changing to another camera in the Mahamantapam. Namaste and thank you. Arahara Namah Parvati Pataye Arahara Mahadeva.